नमस्ते नमोनमः लक्ष्मीनारायणस्य चन्द्रगुप्तस्य चिन्हनन्दनमस्य विजयलक्ष्मीनारायणस्य अजितेशनामस्य हरितगोविन्दनामस्य नामस्य अपारनामस्य सुरेन्द्रनामस्य इक्ष्वाकुपुत्रस्य रघुनामस्य सुजातनामस्य धात्रिनामस्य अश्वनामस्य अशोकपुत्रस्य वेदैकनामस्य रामनामस्य पुनः संगनामस्य चिरनामस्य सुपालनामस्य मलेश्वरीनामस्य लक्ष्मीकृष्णनामस्य निलयनामस्य इंद्रकृष्णनामस्य भद्राक्षीनामस्य वासुदेवनामस्य वाणीनामस्य मधुरनामस्य रमानामस्य वेदनामस्य वेंकटनामस्य पावनीनामस्य कौशलकृष्णकार्तिकेयनामस्य मोक्षनामस्य विमलादेवनामस्य अश्वनामस्य चक्रवर्तस्य सदैनामस्य शान्तनामस्य वतगौरवस्य कृष्णानामस्य भक्तानामस्य आदिवरवस्य कालेश्वरनामस्य दक्षिणामस्य जनकरवस्य यशवन्तनामस्य षण्मुखसुन्दरनामस्य विप्लवस्य सामन्तनामस्य नागमणिनामस्य पणितश्रीमालनामस्य उल्लोकवस्य प्रधाननामस्य नागमणिनामस्य वेणवस्य सत्यनारायणनामस्य आदिनामस्य विभजकवस्य नरेन्द्रनामस्य सीतामहानामस्य कमलवस्य वेंकटेश्वरनामस्य रामलक्ष्मणामस्य रामकृष्णनामस्य नामस्य सर्वब्रह्मस्य अश्वरोजमानस्य कौण्डिन्यवस्य नामस्य कृष्णनामस्य प्रणामस्य चन्नैरवस्य नामस्य लक्ष्मीनामस्य भक्तिनामस्य आर्यभगवस्य नामस्य तुलसीनामस्य पितृवस्य चन्द्रविश्वनामस्य सीतानामस्य नागेन्द्रनामस्य राजानामस्य वरवरवस्य गोपैनामस्य रमणनामस्य चन्नानामस्य नागप्रसन्ननामस्य प्रियावस्य सुपलक्ष्मीनामस्य करुणाकरनामस्य ममतानामस्य कमलनामस्य श्रीनामस्य सावित्रनामस्य अश्वरोजमानस्य भुवननामस्य केशवनामस्य देवीनामस्य पावननामस्य वेंकटनामस्य लक्ष्मीनामस्य भवननामस्य गंगानामस्य रमादेवनामस्य गंगानामस्य भद्रनामस्य भद्रनामस्य दपपालवस्य युवानामस्य नागेश्वरनामस्य गोपालनामस्य कमलनामस्य धनुर्नामस्य धर्मनामस्य मार्कण्डेयवस्य नागेश्वरनामस्य अनुषानामस्य कमलनामस्य लक्षणनामस्य धनदक्षिणामस्य कमलनामस्य विमलेश्वरनामस्य यमनामस्य अश्वनामस्य वेदान्तस्य राजेश्वरीनामस्य उमामहेश्वरनामस्य सोलामस्य विद्यानामस्य चित्तनामस्य गोपेकृष्णनामस्य कर्कटानामस्य विजयकुमारनामस्य सुधाकरनामस्य पेरन्द्रवस्य नागेश्वरनामस्य भद्रनामस्य ऋषभवस्य निरुपदानामस्य शिववाणीनामस्य कमलनामस्य हिमालयनामस्य माहेश्वरीनामस्य जनकनामस्य सुमनामस्य जनकनामस्य सुभाषनामस्य वाणीनामस्य छत्रवस्य रमेशनामस्य हेमानामस्य मधुरामस्य वेंकटेश्वरनामस्य पुष्पावतीनामस्य तालवस्य शैलनामस्य लक्ष्मीनामस्य सपनवस्य सत्यवाक्यनामस्य ज्योतिनामस्य दशनामस्य कृष्णानामस्य लक्ष्मीनामस्य चिन्नरमस्य कटिकेशवनामस्य कवितानामस्य कुण्डकवस्य वेंकटप्रदानामस्य उषानामस्य कालिदासस्य यमुनानामस्य लक्ष्मीनामस्य कलकपत्रस्य गुणवाक्यनामस्य सीतानामस्य लोकपत्रस्य रामबाबुनामस्य कृष्णकुमारनामस्य पुट्टामपत्रस्य सीतारामनामस्य नागेन्द्रनामस्य विभागपत्रस्य कृष्णारामनामस्य श्रीपन्नामस्य दानापत्रस्य रामानामस्य सुजातनामस्य लोकपत्रस्य कोटेश्वरनामस्य नागदेवनामस्य चट्टानपत्रस्य गुरुप्रधाननामस्य राज्यलक्ष्मीनामस्य नाभिलपत्रस्य विभागनामस्य विजयलक्ष्मीनामस्य कमलनामस्य कृष्णनामस्य भाग्यनामस्य वेणपत्रस्य रमणानामस्य सुशीलनामस्य मदनपत्रस्य अनन्तनामस्य हमादेवनामस्य वेदलपत्रस्य रामनामस्य नागलक्ष्मीनामस्य
पवनगोत्रस्य वेङ्कटकुमारनामधेयस्य अखिलक्ष्मीनामधेयः नकलगोत्रस्य वेङ्कटनामधेयस्य भाग्यलक्ष्मीनामधेयः श्रीचक्रगोत्रस्य कृष्णप्रसादनामधेयस्य विजयलक्ष्मीनामधेयः शेखरगोत्रस्य नारायणनामधेयस्य रामान्यनामधेयः चन्द्रगोत्रस्य गोपेशनामधेयस्य नागसंज्ञानामधेयः तारकगोत्रस्य नामनामधेयस्य धर्मनामधेयः परिवारगोत्रस्य नामनामधेयस्य संयुक्तनामधेयः पंचगोत्रस्य कृष्णानामधेयस्य हरेश्वरीनामधेयः परिवारगोत्रस्य समरानामधेयस्य चन्द्रकलानामधेयः परिवारगोत्रस्य नामधेयस्य रमादेवनामधेयः सदानगोत्रस्य सुपालनामधेयस्य कृष्णमार्गनामधेयस्य रमादेवनामधेयः कनकगोत्रस्य वेङ्कटेश्वरनामधेयस्य घटेश्वरनामधेयः परिवारगोत्रस्य कोटेश्वरनामधेयः कोटनामधेयस्य हारिकानामधेयः अश्वरोहिमानस्य स्वगोत्रस्य सत्यनारायणनामधेयस्य राणीनामधेयः पिप्पलगोत्रस्य क्रान्तकुमारनामधेयस्य सरितानामधेयः परिवारगोत्रस्य पुल्लानामधेयस्य खरगोत्रनामधेयः वज्रगोत्रस्य मित्रनामधेयस्य त्रिलक्ष्मीनामधेयः चिट्टबलगोत्रस्य मल्लिकार्जुननामधेयस्य शान्तिनामधेयः जनकगोत्रस्य साईबाबानामधेयस्य रुक्मिणीनामधेयः हिरण्यगोत्रस्य सत्यनारायणनामधेयस्य प्रवीणनामधेयः पुनर्गोत्रस्य राघवनामधेयः तिरुपतिनामधेयस्य अनुषानामधेयः अश्वरोहिमानस्य पुट्टागोत्रस्य पुण्डारनामधेयस्य नामधेयः अश्वरोहिमानस्य नवगोत्रस्य कोटिनामधेयस्य राजनामधेयः सत्यनारायणनामधेयस्य कृष्णकुमारनामधेयः नामधेयस्य मोडगोत्रस्य विद्याश्वरनामधेयस्य शरत्चोदनामधेयः जयजमनामधेयस्य अश्वरोहिमानस्य पुट्टागोत्रस्य जानारनामधेयस्य आजलक्ष्मीनामधेयः पार्थकुमारगोत्रस्य चन्द्रानामधेयस्य ज्वालिबाईनामधेयः उल्लाटगोत्रस्य वेङ्कटेश्वरनामधेयस्य जगदानामधेयः अमरीशनामधेयस्य उल्लाटगोत्रस्य रामकोटेश्वरनामधेयस्य कुलनामधेयः हरीशनामधेयस्य पिप्पालगोत्रस्य सत्यनारायणनामधेयस्य वाणिज्यनामधेयः उल्लाटगोत्रस्य अर्चमधेयनामधेयस्य जयनामधेयः पिप्पालगोत्रस्य वेणुकुमारनामधेयस्य विवेकानन्दनामधेयः हरिदानामधेयः पिप्पालगोत्रस्य नामधेयस्य सरोजिनीनामधेयः जयगोत्रस्य जनमलगोत्रस्य वेङ्कटेश्वरनामधेयस्य मन्दिरानामधेयः पुनर्गोत्रस्य चैतन्यनामधेयस्य रामकृष्णनामधेयः भास्वरगोत्रस्य मृडैमोहननामधेयस्य नागलक्ष्मीनामधेयः कोटनगोत्रस्य मोहननामधेयस्य पद्मावतीनामधेयः जनमलगोत्रस्य लक्ष्मीनामधेयस्य लक्ष्मीनामधेयः पराधरगोत्रस्य विजयनामधेयस्य सत्यवदनामधेयः पद्मगोत्रस्य वेङ्कटकुमारनामधेयः मल्लिकानामधेयः योगेश्वराजनामधेयस्य अम्बलगोत्रस्य रमानामधेयस्य राघवेन्द्रनामधेयस्य कुलगोत्रस्य नागेश्वरनामधेयस्य सम्प्राज्यनामधेयः अश्वरोहिमानस्य जयगोत्रस्य जडमाद्रानामधेयस्य कोटेश्वरीनामधेयः मूलगोत्रस्य जयमाद्रानामधेयस्य राज्यलक्षणामधेयः कस्तूरीनामधेयः कम्बालगोत्रस्य सत्यनारायणनामधेयस्य विजयलक्ष्मीनामधेयः वेङ्कटस्नेहानामधेयः योगगोत्रस्य वेङ्कटेश्वरनामधेयस्य सुनीलकुमारनामधेयस्य मौलिकानामधेयः पिप्पलगोत्रस्य भानुलक्ष्मीनामधेयस्य ललितानामधेयः गोपालगोत्रस्य दृढभारिणामधेयस्य जयेन्द्रनामधेयः चन्द्रगोत्रस्य नागेश्वरनामधेयस्य नागमण्डनामधेयः पिप्पलगोत्रस्य सूर्यनागेश्वरनामधेयस्य सुनीतनामधेयः शिवगोत्रस्य कुमारनामधेयस्य काव्यानामधेयः पटुनगोत्रस्य वेङ्कटरामानामधेयस्य वाणीनामधेयः कमलगोत्रस्य वेङ्कटेश्वरनामधेयस्य देवीनामधेयः पिडवागोत्रस्य वेङ्कटेश्वरनामधेयस्य अरुणकुमारनामधेयः रघुवंशस्य कुलगोत्रस्य दैत्यराजनामधेयस्य पार्वतीनामधेयः वामनगोत्रस्य वेङ्कटलक्ष्मीकुमारनामधेयः जयनामधेयस्य अनन्तलक्ष्मीनामधेयस्य जनकगोत्रस्य कृष्णारामनामधेयस्य वार्तयानामधेयः कमलगोत्रस्य नागलिङ्गेश्वरनामधेयस्य भवानीनामधेयः पुट्नागोत्रस्य तिरुवेङ्कटकोडिनामधेयस्य त्रिवेणीनामधेयः नागेन्द्रगोत्रस्य रामारामनामधेयस्य वीरराघवनामधेयः कमलगोत्रस्य नागराजनामधेयस्य नागराजनामधेयः कमलगोत्रस्य जयनामधेयस्य पुलमनामधेयः परिमलगोत्रस्य भास्करनामधेयस्य शङ्करनामधेयः गङ्गागोत्रस्य रामकृष्णनामधेयस्य प्रवीणनामधेयः वासीविष्णुनाथगोत्रस्य रामाजनामधेयस्य जयचक्रगोत्रस्य ललितानामधेयस्य भवानीनामधेयः विडवागोत्रस्य भारतनामधेयः दुर्गानामधेयस्य गोत्रस्य हरिकृष्णनामधेयस्य लक्ष्मीनामधेयः जन्यगोत्रस्य श्रीनोनामधेयस्य कुमारनामधेयः कमलगोत्रस्य श्रीनभाजनामधेयस्य नागाख्यनामधेयः पुट्टागोत्रस्य श्रीनिवासनामधेयस्य धनलक्ष्मीनामधेयः पुण्यकृष्णगोत्रस्य विष्णुवर्धननामधेयस्य सीतामहालक्ष्मीनामधेयः कलगोत्रस्य रञ्जनामधेयस्य सीतमनामधेयः अश्वरोहिमानस्य कुलगोत्रस्य कृष्णानामधेयस्य नागमनामधेयः रघुकुलगोत्रस्य वेङ्कटेश्वरराजनामधेयस्य विजयलक्ष्मीनामधेयः पिडबलगोत्रस्य वेङ्कटेश्वरनामधेयस्य
चिट्टमनामधस्य गौरवागोत्रस्य नामधस्य नमादेवनामधस्य गिरणगोत्रस्य आदिरामनामधस्य जगत्मेनामधस्य यमनिर्गोत्रस्य नवायनामधस्य मानानामधस्य विभागोत्रस्य मलयकृष्णनामधस्य सीतामहालक्ष्मीनामधस्य गणवागोत्रस्य लक्ष्मणनामधस्य सीतानामधस्य पुट्टामधस्य लक्ष्मणनामधस्य वेंकटरामनामधस्य देवगोत्रस्य राजदेवनामधस्य अश्विनीनामधस्य कमलगोत्रस्य नामनामधस्य कनकमनामधस्य कमलगोत्रस्य विजयनामधस्य पुट्टानामधस्य गिरणगोत्रस्य जन्मनामधस्य वाणीतरङ्गनामधस्य कुलगोत्रस्य धर्मगोत्रस्य विजयनामधस्य मध्यमगोत्रस्य श्रीनिवासनामधस्य नंदनामधस्य कुलगोत्रस्य नागेश्वरनामधस्य अन्नपूर्णामधस्य दानकुटुम्बस्य कुलगोत्रस्य रामनामधस्य वीरेन्द्रनामधस्य श्रीनामधस्य अग्निगोत्रस्य सीतारामनामधस्य तेजस्वीनामधस्य विजयगोत्रस्य देवनामधस्य विजयनामधस्य गुणागोत्रस्य कृष्णानामधस्य वेंकटनामधस्य विजयगोत्रस्य रमेशनामधस्य नामधस्य चमेलगोत्रस्य वीरवागनामधस्य माधवनामधस्य मोगलगोत्रस्य सावित्रीनामधस्य राजदेवनामधस्य जनेन्द्रनामधस्य कटमागोत्रस्य गोपालनामधस्य देवीनामधस्य गोत्रस्य कोटेश्वरनामधस्य बालनामधस्य निवागोत्रस्य किशोरनामधस्य जगत्मेनामधस्य गमनगोत्रस्य नागांजनेनामधस्य स्वाधीनामधस्य निवागोत्रस्य जगदेनामधस्य अधरेनामधस्य कल्याणगोत्रस्य सत्यनारायणनामधस्य सुधानामधस्य वेंकटगोत्रस्य चारनामधस्य वेंकटनामधस्य करगमागोत्रस्य वेंकटजयनामधस्य विजयकुमारनामधस्य करगमागोत्रस्य प्रदादनामधस्य सत्यवदनामधस्य गिरणगोत्रस्य नागेश्वरनामधस्य विजयलक्ष्मीनामधस्य वेंकटगोत्रस्य पत्रगनामधस्य शशिगणनामधस्य चंद्रगोत्रस्य गंगारनामधस्य राजलक्ष्मीनामधस्य मण्डलगोत्रस्य शैलक्ष्मीनामधस्य गंधेनामधस्य चंद्रमागोत्रस्य रंगारनामधस्य कृष्णवेनामधस्य ईश्वरीनामधस्य गिरणगोत्रस्य लिंगेनामधस्य माधवेनामधस्य गणेशकुमारनामधस्य पुत्रनामधस्य रामनामधस्य सुष्मानामधस्य पुष्पगोत्रस्य सुरेशराजनामधस्य लक्ष्मीनामधस्य काश्यपगोत्रस्य इंद्रदेवनामधस्य कुमारनामधस्य श्रीवरलक्ष्मीनामधस्य देवागोत्रस्य कृष्णकिशोरनामधस्य सुनीलनामधस्य नामधस्य आत्रेयगोत्रस्य केदारनामधस्य राजगानामधस्य सदानवपंचगोत्रस्य दुर्गामदानामधस्य राजेश्वरीनामधस्य रुद्राक्षगोत्रस्य नागराजनामधस्य दैत्यनामधस्य चमेलगोत्रस्य अनन्तरामनामधस्य लक्ष्मीनामधस्य कुमारगोत्रस्य कृष्णमूर्तनामधस्य दुर्गानामधस्य कमलगोत्रस्य त्रिदयनामधस्य आदिलक्ष्मीनामधस्य जगन्नाथगोत्रस्य अंजनीनामधस्य रजनीनामधस्य मधुरगोत्रस्य भागोपालनामधस्य नागवेंकटगोत्रस्य मार्कण्डेयगोत्रस्य दुर्गाप्रसादनामधस्य कृपानामधस्य गणिवागोत्रस्य नागविश्वनाथनामधस्य रमादेवनामधस्य अंजनीनामधस्य मणिभद्रब्रह्मगोत्रस्य शोभादेवनामधस्य लक्ष्मीकुमारनामधस्य कमलनामधस्य रुद्रामनामधस्य वेंकटरामनामधस्य चंडिलगोत्रस्य मल्लेनामधस्य कृष्णकुमारनामधस्य वरदन्द्रमहर्षगोत्रस्य श्रीनभद्रावनामधस्य लक्ष्मीनामधस्य गणिवागोत्रस्य सत्यनारायणनामधस्य सत्यवदनामधस्य कौण्डिल्यगोत्रस्य उमामहेश्वरनामधस्य प्रमेयनामधस्य उद्धवगोत्रस्य वेंकटनारायणनामधस्य वेंकटनामधस्य उमागोत्रस्य राजगोपालनामधस्य ज्योतिनामधस्य विमलगोत्रस्य प्रदादनामधस्य वेंकटदुर्गाकुमारनामधस्य वेंकटगोत्रस्य बालगणेश्वरनामधस्य वेंकटलक्ष्मीनामधस्य वेंकटगोत्रस्य वेंकटेश्वरनामधस्य लक्ष्मीनामधस्य जनेन्द्रगोत्रस्य कुमारनामधस्य राधानामधस्य भवनगोत्रस्य कुटुम्बनामधस्य स्वाधीनामधस्य यादवगोत्रस्य अजयकुमारनामधस्य रजनीनामधस्य भवनगोत्रस्य सत्यभावनामधस्य स्वर्णकुमारनामधस्य कान्तालगोत्रस्य रविकुमारनामधस्य ज्योतिनामधस्य नागकार्तिकनामधस्य कपालगोत्रस्य यादवनामधस्य उषानामधस्य कौण्डिन्यमहागोत्रस्य मंगलनामधस्य स्वराज्यनामधस्य ग्रन्थगोत्रस्य प्रदादनामधस्य जयकुमारनामधस्य देवगोत्रस्य अंजबाबनामधस्य स्वप्नानामधस्य विभागोत्रस्य वेणुमाष्टकामनामधस्य राजनामधस्य दगडेगोत्रस्य सत्यनारायणनामधस्य क्षमनामधस्य जागरणस्य वेदभागोत्रस्य वेंकटनामधस्य सिद्धनामधस्य जागरणस्य वशिष्ठगोत्रस्य रोजानामधस्य जनकानामधस्य जयरामराजनामधस्य कनकगोत्रस्य रामप्रसादनामधस्य राजलक्ष्मीनामधस्य कोरगणगोत्रस्य मकण्डेयनामधस्य कृष्णकुमारनामधस्य सुमनगोत्रस्य श्रीकुमारनामधस्य राजलक्ष्मीनामधस्य गणिवागोत्रस्य रामबाबनामधस्य नामधस्य जागरणस्य पुट्टागोत्रस्य सत्यनारायणनामधस्य सरस्वतीनामधस्य अभिमदेकनामधस्य बुधनगोत्रस्य चन्द्रदेवनामधस्य वेंकटनामधस्य चिट्टिलगोत्रस्य वेंकटेश्वरनामधस्य भुवनगोत्रस्य भास्करनामधस्य
सुलोचनामधेवत्या देवचक्रवर्तस्य नागप्रदानवनामधस्य उच्चारणनामधेवत्या कुटुम्बस्य दुर्जटवर्तस्य सिंहवादनामधस्य नागलक्ष्म्यामधेवत्याः अश्वरोजमानस्य अश्वरोजमानस्य कुम्भारपुत्रस्य निर्दयकृष्णामधस्य दुर्गानामधेवत्याः दुर्गानामधेवत्याः कणिमलपुत्रस्य नरसिंहनामधस्य विजयलक्ष्म्यामधेवत्याः कुटुम्बस्य कणिमारपुत्रस्य नागेश्वरनामधस्य भैरवनामधेवत्याः कुटुम्बस्य नडपटवत्रस्य स्पन्दनामधेवत्याः संज्ञानामधेवत्याः कुटुम्बस्य रसुलकुटुम्बस्य आदिनामधेवत्याः प्रमेयनामधेवत्याः कुटुम्बस्य कपकौननिरमाधवत्रस्य नागेश्वरनामधस्य कृष्णलेलिनामधस्य कुटुम्बस्य किमरवत्रस्य कृष्णारनामधस्य सरस्वतीनामधेवत्याः कुटुम्बस्य वेदवत्रस्य कृष्णानामधस्य पद्मावतीनामधेवत्याः कुटुम्बस्य कडिवारपुत्रस्य सबलिङ्गनामधस्य ढोकारामधस्य लक्ष्मीनामधेवत्याः कुटुम्बस्य केमेरवत्रस्य नन्दनामधस्य नागनामधेवत्याः कुटुम्बस्य माधानवत्रस्य गोपीकुमारनामधस्य नव्यकृष्णकुमारनामधेवत्याः कुटुम्बस्य माधानवत्रस्य किशोरकुमारनामधस्य लक्ष्मीनामधेवत्याः कुटुम्बस्य माधानवत्रस्य सुपारवनामधस्य कृष्णकुमारनामधेवत्याः कुटुम्बस्य कमलमाजवत्रस्य जगदैनामधस्य आञ्जनेयनामधस्य सावित्रनामधेवत्याः कुटुम्बस्य जनमणवत्रस्य अनुराधनामधस्य शान्तकुमारनामधेवत्याः कुटुम्बस्य गंगाधरवत्रस्य अंकैनामधस्य मार्गमनामधेवत्याः कुटुम्बस्य कमलमाजवत्रस्य नागाक्षत्रामधस्य अंकैनामधस्य कुमारनामधेवत्याः कुटुम्बस्य नारायणवत्रस्य रामकृष्णनामधस्य भाग्यलक्ष्मीनामधेवत्याः कुटुम्बस्य वरवरवत्रस्य कृष्णनामधस्य कृष्णनामधेवत्याः कुटुम्बस्य वरवरवत्रस्य गोवर्धननामधस्य कृष्णकुमारनामधेवत्याः कुटुम्बस्य ज्ञानवत्रस्य नाथानामधेवत्याः रुक्मिणीनामधेवत्याः कुटुम्बस्य अभोरवत्रस्य वेंकटेश्वरनामधस्य कुमारनामधेवत्याः कुटुम्बस्य भद्रदत्तवत्रस्य शंकराचार्यनामधस्य नागलक्ष्मीनामधेवत्याः कुटुम्बस्य नागदेवत्रस्य रमेशनामधस्य मन्त्रनामधेवत्याः कुटुम्बस्य कोणार्कवत्रस्य नागेश्वरनामधस्य पद्मावतीनामधेवत्याः कुटुम्बस्य नागमनेन्द्रवत्रस्य लुब्धनामधस्य विक्रमनामधेवत्याः कुटुम्बस्य कोणार्कवत्रस्य रामारामनामधस्य लक्ष्मीनामधेवत्याः कुटुम्बस्य उप्पालवत्रस्य राधाकुमारनामधेवत्याः रामकृष्णनामधस्य नरेन्द्रवत्मजनामधेवत्याः कुटुम्बस्य जम्बालवत्रस्य ललितारामायणामधस्य निर्मलामधेवत्याः कुटुम्बस्य कडिवारवत्रस्य वेंकटेश्वरनामधस्य शुभनामधेवत्याः कुटुम्बस्य शेखरवत्रस्य वेंकटकृष्णनामधस्य श्रावणीनामधेवत्याः कुटुम्बस्य शेखरवत्रस्य सायकृष्णनामधस्य गोपनामधेवत्याः कुटुम्बस्य छत्रबलवत्रस्य वेंकटनिवासनामधस्य लक्ष्मीवसुन्धरादेवनामधेवत्याः कुटुम्बस्य भुट्नावत्रस्य धनेन्द्रनामधस्य नागकृष्णनामधेवत्याः कुटुम्बस्य नरेन्द्रनामधस्य लिङ्गमनामधेवत्याः कुटुम्बस्य ग्रन्थसर्वत्रस्य विष्णुपदानामधस्य त्रिदेवीनामधेवत्याः कुटुम्बस्य शोभद्रस्य वेंकटेश्वरनामधस्य वेंकटदत्तारामनामधेवत्याः किताबपुत्रोद्भवस्य नागेन्द्रनामधस्य विराजनामधेवत्याः कुटुम्बस्य दधरावत्रस्य कृष्णकुमारनामधस्य श्रावणीनामधेवत्याः कुटुम्बस्य भद्रदत्तवत्रस्य लक्ष्मणाचार्यनामधस्य दत्तानामधेवत्याः लक्ष्मणेन्द्रनामधस्य वरलक्ष्मीनामधेवत्याः काकलवत्रस्य अजिनवादनामधस्य वाणीनामधेवत्याः रेखवत्रस्य कृष्णाचार्यनामधस्य भारतनामधेवत्याः वेणुवत्रस्य वेंकटेश्वरनामधस्य शुभनामधेवत्याः जगन्नाथवत्रस्य महेश्वरनामधस्य शुभदानामधेवत्याः जनकवत्रस्य नागकृष्णनामधस्य वेंकटनामधस्य रघुमहर्षवत्रस्य सत्यनारायणनामधस्य सुशेषनामधेवत्याः कमलवत्रस्य कृष्णकुमारनामधस्य कल्याणगोपीनामधस्य रमादेवनामधस्य भुवनवत्रस्य प्रदानामधस्य लक्ष्मीनामधेवत्याः जगन्नाथवत्रस्य बाहुनामधस्य रामनामधस्य पगडवत्रस्य राजेश्वरनामधस्य रमादेवनामधस्य जगन्नाथवत्रस्य वेंकटनामधस्य स्वामीनामधस्य येडुवत्रस्य नागकृष्णनामधस्य कृष्णनामधस्य वेदुवारवत्रस्य अभिवेदनामधस्य रत्नामधस्य जवारवत्रस्य सत्यवेदनामधस्य गानामधस्य जवारवत्रस्य रामारामनामधस्य वेंकटनामधस्य उल्लोकवत्रस्य रमेशनामधस्य सुधानामधस्य कमलवत्रस्य हरिकृष्णनामधस्य सुधानामधस्य नकलवत्रस्य गोवर्धननामधस्य गोविन्दनामधस्य धनुर्वत्रस्य अशोकनामधस्य वाग्भीनामधस्य कमलवत्रस्य गोपीनामधस्य विजयनामधस्य कमलवत्रस्य जमराजनामधस्य धर्मरामनामधस्य लक्ष्मी भवानामधस्य प्रकटवत्रस्य पुत्रनामधस्य शिवकुमारनामधस्य भद्रवत्रस्य गोप्रसादेवनामधस्य वेंकटाचलनामधस्य लक्ष्मीकुमारनामधस्य हरिवत्रस्य वेंकटेश्वरनामधस्य पुण्यमनामधस्य अमरान्तवत्रस्य जगदेवनामधस्य विजयनामधस्य छत्रबलवत्रस्य सत्यकुमारनामधस्य सत्यनामधस्य नारायणवत्रस्य आञ्जनेयनामधस्य वसन्तनामधस्य कमलवत्रस्य उत्तमनामधस्य सावित्रीनामधस्य जगदेवनामधस्य उदयनामधस्य देवनामधस्य भद्रवत्रस्य कोटिनामधस्य वाणीनामधस्य कमलवत्रस्य वेंकटेश्वरनामधस्य वेंकटसत्यमनामधस्य सत्यमनामधस्य कमलवत्रस्य जयप्रदानामधस्य लक्ष्मीनामधस्य कुटुम्बस्य विष्णुवत्रस्य
आञ्जनेयनामधस्य रामनामधस्य जगन्नाथस्य रामनामधस्य धर्मनामधस्य विभागस्य जगन्नाथनामधस्य पद्मावतीनामधस्य रामनामधस्य वरुणनामधस्य दत्तदेवनामधस्य लक्ष्मीनामधस्य नारायणनामधस्य अनंतरंजनामधस्य वेंकटरमनामधस्य माधवनामधस्य रामकृष्णनामधस्य नारायणनामधस्य गौरवामधस्य रामगुणनामधस्य माधवेन्द्रनामधस्य ब्रह्मनामधस्य हनुमंतनामधस्य वेणुनामधस्य गणपतिनामधस्य वेंकटेशनामधस्य कल्याणनामधस्य पद्मावतीनामधस्य राजजगन्नामधस्य अनुग्रहनामधस्य गंगाधरनामधस्य विजयनामधस्य नारायणनामधस्य जयनामधस्य दुर्गानामधस्य लक्ष्मीनामधस्य जयनामधस्य वेंकटेश्वरनामधस्य राधानामधस्य मधुरनामधस्य वेंकटेश्वरनामधस्य कमलनामधस्य वेणुबाबनामधस्य शोभानामधस्य वेणुबाबनामधस्य हरिकृष्णनामधस्य माधवेनामधस्य हनुमनामधस्य वेंकटेश्वरनामधस्य कृष्णवेणुनामधस्य धर्मभगवतस्य जडवानामधस्य सत्यवनामधस्य जयगुरुवतस्य वेंकटेनामधस्य सत्याय सत्यवनामधस्य श्रीजगन्नाथस्य वेंकटेश्वरनामधस्य विजयनामधस्य जयगुरुवतस्य रामकृष्णनामधस्य रामनामधस्य ज्ञानवतस्य अनन्तरामनामधस्य राणीनामधस्य वेणुबाबनामधस्य सीतारामनामधस्य सत्यवनामधस्य नगरवतस्य नारायणनामधस्य रामनामधस्य जयगुरुवतस्य कृष्णनामधस्य ललावतीनामधस्य पौर्णवतस्य विजयनामधस्य वेंकटरामनामधस्य इप्पलवतस्य किशोरकुमारनामधस्य चन्द्रनामधस्य धाडिपडवतस्य वेणुगोपालनामधस्य सुधाकरनामधस्य कवनवतस्य आञ्जनेयनामधस्य मंगमनामधस्य कवनवतस्य गोपालकृष्णनामधस्य सिन्दूरनामधस्य कवनवतस्य जन्मनामधस्य पद्मावतीनामधस्य जनभारवतस्य वेदविनामधस्य रत्ननामधस्य श्रीवस्तुवतस्य माधवराजनामधस्य राधेश्वरीनामधस्य पत्नीवतस्य नागेन्द्राजनामधस्य वाणीनामधस्य जयगौरवतस्य तमिळनामधस्य लक्ष्मीनामधस्य उपलवतस्य रामकृष्णनामधस्य नागनामधस्य भारतभागवतस्य आञ्जनेयनामधस्य भवानीनामधस्य कमलवतस्य वेंकटेश्वरनामधस्य तिरुसमनामधस्य मनोरवतस्य विनोदनामधस्य वेंकटरमनामधस्य रूपवतस्य रामनामधस्य अन्नपूर्णामधस्य लक्ष्मीवतस्य जयनामधस्य दुर्गानामधस्य चित्रपटवतस्य नरसिंहनामधस्य कृष्णकुमारनामधस्य कमलवतस्य वेंकटेश्वरनामधस्य जगन्नाथनामधस्य कमलवतस्य आञ्जनेयनामधस्य वेंकटेश्वरनामधस्य शिवलक्ष्मीनामधस्य मन्मथवतस्य वेंकटेश्वरनामधस्य रमादेवनामधस्य कलकटवतस्य बोधिनामधस्य रङ्गमनामधस्य देवादिनामधस्य रमणामधस्य कलकटवतस्य ध्रुवनामधस्य कवितानामधस्य मनोरवतस्य वेंकटेश्वरनामधस्य धर्मनामधस्य अज्ञेयवतस्य राममोहनरावनामधस्य स्वप्नानामधस्य कमलवतस्य हनुमन्तरावनामधस्य जयकुमारनामधस्य कमलवतस्य लक्ष्मीनारायणनामधस्य नागनामधस्य रेजगवतस्य रामनामधस्य दिगन्यानामधस्य पुरन्दरवतस्य सोमनामधस्य वेंकटरमनामधस्य गदावतस्य नागेश्वरनामधस्य गुणेश्वरीनामधस्य गणगौरवतस्य सीतारामनामधस्य जयपालनामधस्य कृष्णकुमारनामधस्य जगदेवतस्य जयवादनामधस्य वसन्तनामधस्य वदनवतस्य गुरुप्रदानामधस्य प्रधाननामधस्य जयदेवतस्य केशवनामधस्य ज्योतिनामधस्य वीरेन्द्रवतस्य नागेश्वरनामधस्य भद्रमनामधस्य प्रतिभागवतस्य वीरामुद्रनामधस्य कृष्णकुमारनामधस्य जागरूकस्य वीरमाधवतस्य वेंकटेश्वरनामधस्य सुदयनामधस्य जागरूकस्य हरिन्द्रवतस्य कुमारनामधस्य राजराजेश्वरीनामधस्य जयभद्रवतस्य कोटेश्वरनामधस्य नागगोविन्दनामधस्य धान्यनामधस्य कनकौरवतस्य रामाञ्जनेयनामधस्य भव्यकुमारनामधस्य जागरूकस्य यल्लावतस्य जयवद्रनामधस्य उजारनामधस्य जागरूकस्य व्यापारवतस्य मंगलायनामधस्य भुवनकुमारनामधस्य दुर्गाभवाननामधस्य कनकौरवतस्य मुक्तैनामधस्य झांसीरामनामधस्य जागरूकस्य वीरभागवतस्य वेंकटकृष्णानामधस्य लक्ष्मीनरसिंहनामधस्य जागरूकस्य कमलवतस्य गोवर्धननामधस्य वेंकटविजयकुमारनामधस्य कनकौरवतस्य जडवादनामधस्य रमादेवनामधस्य सागरवतस्य रविन्द्रवतस्य नगेशबाबुनामधस्य नागसेनामधस्य केवलवतस्य सावित्रीनामधस्य गोपालकृष्णनामधस्य परिवारवतस्य नागवल्लेश्वरनामधस्य राधानामधस्य सुगमवतस्य आञ्जनेयनामधस्य विजयनामधस्य भरतवतस्य सत्यनारायणनामधस्य सौभाग्यवतनामधस्य कमलवतस्य जडवादनामधस्य लक्ष्मीदुर्गनामधस्य जनवतस्य पार्वतनामधस्य लोजयनामधस्य जागरूकस्य चन्नबलवतस्य कृष्णनामधस्य ब्रह्मनामधस्य जागरूकस्य तस्यवतस्य रामलिंगेश्वरनामधस्य विजयदुर्गनामधस्य जागरूकस्य चण्डपार्वतस्य नागनामधस्य शोभानामधस्य जागरूकस्य जगदेवतस्य जडवादनामधस्य कृष्णकुमारनामधस्य जागरूकस्य मित्रवतस्य सर्वेश्वरनामधस्य विजयेश्वरीनामधस्य जागरूकस्य कमलवतस्य जडवादनामधस्य पद्मावतीनामधस्य जागरूकस्य श्रीमलवतस्य नागराजनामधस्य कल्पनामधस्य जागरूकस्य
कौशलगोत्रस्य रामेणावधस्य इन्द्रनामधस्य कुटुम्बस्य चित्रगोत्रस्य मधुसूदनरावनामधस्य धृदेवीनामधस्य कुटुम्बस्य मित्रगोत्रस्य जणवादरावनामधस्य विजयलक्ष्मीनामधस्य कुटुम्बस्य वसन्तगोत्रस्य जयप्रियनामधस्य विघ्नेशनामधस्य चन्द्रिकानामधस्य पद्मनगोत्रस्य सायभास्करनामधस्य श्रीनामधस्य जयभास्करनामधस्य चन्द्रिकानामधस्य पावलगोत्रस्य रङ्गरेटनामधस्य वेङ्कटरामनामधस्य कुटुम्बस्य वेदगोत्रस्य चन्द्रेनामधस्य चन्द्रेनामधस्य चन्द्रगोत्रस्य हनुमन्तरावनामधस्य राजेश्वरीनामधस्य गंगाधरगोत्रस्य अजयतारावनामधस्य वेङ्कटरमणामधस्य कुटुम्बस्य प्रसरगोत्रस्य सरितानामधस्य शुक्मासम्पत्नामधस्य वाग्भागोत्रस्य सुब्बारावनामधस्य वेङ्कटलक्ष्मी पद्मावतीनामधस्य जयगोत्रस्य वाजेश्वरावनामधस्य पद्मावतीनामधस्य चन्द्रभागोत्रस्य देवकृष्णनामधस्य रामकृष्णनामधस्य पेडबलगोत्रस्य वेणुबाबनामधस्य रुणानामधस्य कुटुम्बस्य पेडबलगोत्रस्य वेणुकृष्णनामधस्य कृष्णकुमारनामधस्य कुटुम्बस्य पेडबलगोत्रस्य रजनीनामधस्य वेङ्कटलक्ष्मीनामधस्य सुब्रह्मण्यनामधस्य भोगण्डगोत्रस्य निवादरावनामधस्य राणीनामधस्य कुटुम्बस्य दम्बालगोत्रस्य पद्मानामधस्य ज्योतिनामधस्य कुटुम्बस्य पालगोत्रस्य सत्यालनामधस्य राधानामधस्य कुटुम्बस्य पेडबलगोत्रस्य बाबुलनामधस्य विजयानामधस्य कुटुम्बस्य पुट्टालगोत्रस्य गोकुलनामधस्य धनलक्ष्मीनामधस्य कुटुम्बस्य माधान्दोलगोत्रस्य वर्णनामधस्य नागनामधस्य कुटुम्बस्य पेट्टलगोत्रस्य कृष्णारिकनामधस्य हिन्दूनामधस्य कुटुम्बस्य धन्यमल्लेवारोत्रस्य निवासनामधस्य देवीनामधस्य कुटुम्बस्य ग्रन्थधरगोत्रस्य चौकुमारनामधस्य लक्ष्मीकान्तनामधस्य कुटुम्बस्य गंगागोत्रस्य कमलाजनामधस्य राणीनामधस्य कुटुम्बस्य पिडमागोत्रस्य पूर्णचन्द्रनामधस्य नवतानामधस्य कुटुम्बस्य पिडमागोत्रस्य निवासनामधस्य उमावल्लभनामधस्य कुटुम्बस्य पिडमागोत्रस्य वेङ्कटेश्वरनामधस्य लीलावतीनामधस्य कुटुम्बस्य जिलगोत्रस्य दामोदरनामधस्य त्रिवेणीनामधस्य कुटुम्बस्य दीर्घागोत्रस्य रामकृष्णेन्द्रनामधस्य रमादेवीनामधस्य कुटुम्बस्य कश्यपगोत्रस्य रामबाबुनामधस्य शान्तकुमारनामधस्य कश्यपगोत्रस्य नित्यनारायणनामधस्य महालक्ष्मीनामधस्य नरेन्द्रगोत्रस्य नरेन्द्रनामधस्य रत्नकुमारनामधस्य चनेलगोत्रस्य सुधीरनामधस्य नल्लागोत्रस्य भागवतनामधस्य मुद्रगोत्रस्य पुण्यावतीनामधस्य मुद्रगोत्रस्य मधुमणगोत्रस्य नागेश्वरनामधस्य उषारानामधस्य जम्बागोत्रस्य सुजनकान्तिनामधस्य दुर्गाभवानामधस्य कुलोटगोत्रस्य श्रीकान्तनामधस्य सुमतेनामधस्य कुटुम्बस्य कालिदासगोत्रस्य रामरावनामधस्य रामदूतनामधस्य कुटुम्बस्य वामदेवगोत्रस्य राधाकृष्णनामधस्य श्रीनामधस्य कुटुम्बस्य कुमारगोत्रस्य रामकृष्णनामधस्य स्वातीनामधस्य कुटुम्बस्य भारद्वाजगोत्रस्य रामकृष्णनामधस्य सप्तानामधस्य कुटुम्बस्य कुलोटगोत्रस्य वेङ्कटेश्वरनामधस्य सुजातनामधस्य पेडबागोत्रस्य रामकृष्णनामधस्य दिवाजनामधस्य सरितानामधस्य शङ्करगोत्रस्य जनवादरावनामधस्य देवीनामधस्य कुटुम्बस्य यबागोत्रस्य जनवादरावनामधस्य भवानीनामधस्य कुटुम्बस्य पेडबागोत्रस्य कृष्णनामधस्य चोरीनामधस्य कुटुम्बस्य आदिगोत्रस्य वेङ्कटरामकृष्णनामधस्य लक्ष्मीनामधस्य कुटुम्बस्य सानगोत्रस्य हेमलतनामधस्य विक्रानामधस्य पेडबागोत्रस्य रामकृष्णनामधस्य राधेश्वरीनामधस्य कुरुगोत्रस्य वेङ्कटेश्वरनामधस्य वेङ्कटरमणनामधस्य कुटुम्बस्य श्रीधरगोत्रस्य प्रमेयनामधस्य जगन्नामधस्य परमदूतगोत्रस्य वेङ्कटेश्वरनामधस्य मणिकुमारनामधस्य त्रिगोत्रस्य नरेन्द्रनामधस्य रुणानामधस्य मित्रगोत्रस्य वेङ्कटनाथराजगुप्तनामधस्य त्रिदेवीनामधस्य जनपागोत्रस्य अरुणानामधस्य भैरवनामधस्य रामरत्ननामधस्य मित्रगोत्रस्य रमानाथरावनामधस्य कस्तूरीनामधस्य प्रगतिगोत्रस्य राधाकृष्णमूर्तिनामधस्य सत्यवतनामधस्य कुटुम्बस्य प्रकटनगोत्रस्य रमेशनामधस्य कल्याणीनामधस्य श्रीधरगोत्रस्य श्रीधरनामधस्य वेङ्कटरुक्मनामधस्य पेडबलगोत्रस्य नागेश्वरनामधस्य नागरायणामधस्य कुटुम्बस्य सुन्दरस्यगोत्रस्य वेङ्कटदुर्गविजयकुमारनामधस्य नागलक्ष्मीनामधस्य कुटुम्बस्य नन्देश्वरगोत्रस्य श्रीनिवासरावनामधस्य पद्मावतीनामधस्य वीरेन्द्रगोत्रस्य वेङ्कटेश्वरनामधस्य श्रीदेवीनामधस्य कुटुम्बस्य कुलोटगोत्रस्य वेङ्कटकृष्णारावनामधस्य चन्द्रगोत्रस्य वेङ्कटसत्यनारायणनामधस्य कृष्णवेणनामधस्य देवदेवगोत्रस्य कृष्णारावनामधस्य धनश्रीनामधस्य जयगोत्रस्य विजयनामधस्य वरदत्तनामधस्य श्रीमदगोत्रस्य मङ्गैनामधस्य कुमारनामधस्य रकटेगोत्रस्य सुभाषनामधस्य पद्मानामधस्य रकटेगोत्रस्य श्रीकान्तनामधस्य कुमारनामधस्य वेणुगोत्रस्य श्रीनिवासनामधस्य कृष्णकुमारनामधस्य भृङ्गेश्वरगोत्रस्य नागेश्वरनामधस्य नागनामधस्य नागगोत्रस्य रामकृष्णनामधस्य उषादानामधस्य कमलगोत्रस्य वेङ्कटनारायणनामधस्य धनलक्ष्मीनामधस्य जगन्नाथगोत्रस्य वेङ्कटेश्वरनामधस्य सीतमनामधस्य पुट्टालगोत्रस्य वेङ्कटनाथनामधस्य रावणीनामधस्य नागगोत्रस्य जनवाजनामधस्य अनुराधनामधस्य आदिगोत्रस्य लेखनामधस्य विष्णुप्रियनामधस्य चन्द्रगोत्रस्य वेङ्कटनामधस्य विजयलक्ष्मीनामधस्य शिवगोत्रस्य जनवाजनामधस्य कृष्णकुमारनामधस्य तोमनेलगोत्रस्य कुलारनामधस्य श्रावणीनामधस्य
नगरवतस्य बंगारनामधस्य रामनामधस्य चित्रवतस्य वेंकटनामहेश्वरनामधस्य लक्ष्मीनामोहनामधस्य नदरवतस्य प्रीतनामधस्य स्वेदास्वदानामधस्य रेवतस्य रामकृष्णारनामधस्य शिल्पानामधस्य जगन्नामधस्य विदुदानामधस्य जानकतमहतस्य वेंकटरमणामधस्य विजयरत्नामधस्य वीरवरकण्डनामधस्य बालेन्द्रवतस्य नागेश्वरावना नागराजनामधस्य जानदेनामधस्य गौतमवतस्य नागेन्द्रनामधस्य नागराजनामधस्य नगरवतस्य वेंकटकृष्णारनामधस्य लक्ष्मीनामधस्य उत्तरवतस्य रामनामधस्य नकुलनामधस्य जावनमस्य केवलवतस्य राजेन्द्रनामधस्य अश्वदानामधस्य वीरेन्द्रवतस्य दिव्यवतनामधस्य रमादेवनामधस्य रत्नजन्मवतस्य कृष्णमहादेवनामधस्य वेंकटविजयरत्नामधस्य लालप्रियनामधस्य सूर्येन्द्रवतस्य ब्रह्मैनामधस्य कृष्णकुमारनामधस्य सायरत्नामधस्य उत्तरवतस्य हुसैनामधस्य रमादेवनामधस्य जावनमस्य अंबलवतस्य वेंकटनामधस्य ओडीश्वरनामधस्य सुरालवतस्य आंजनेयनामधस्य वेंकटरामनामधस्य केवलवतस्य रमणनामधस्य आदिरत्नामधस्य जावनमस्य मौलवतस्य निलवतनामधस्य रमादेवनामधस्य जावनमस्य कंबलवतस्य राजनामधस्य सिद्धनामधस्य जावनमस्य जंबालवतस्य पूर्णनामधस्य नागरत्नामधस्य जावनमस्य हरिजवतस्य जगन्नाथनामधस्य भवानीनामधस्य पडिबालवतस्य किशोरनामधस्य अनुराधनामधस्य रामादेवनामधस्य शिववतस्य मल्लिकार्जुननामधस्य धनलक्ष्मीनामधस्य दीक्षिणानामधस्य किनलवतस्य रामनामधस्य लक्ष्मीनामधस्य दशरथवतस्य निवासनामधस्य वेंकटरामनामधस्य जावनमस्य पडिबालवतस्य बसवेश्वरनामधस्य वेंकटमहालक्ष्मीनामधस्य धनलवतस्य माधवनामधस्य वेंकटरामनामधस्य जबरवतस्य रविजयनामधस्य वेंकटनामधस्य पडिबालवतस्य राधाकृष्णनामधस्य नागनामधस्य पडिबालवतस्य राजानामधस्य नवादेवनामधस्य पडिबालवतस्य वेंकटेश्वरनामधस्य धर्मनामधस्य हरिवतस्य हनुमन्तनामधस्य धनलक्ष्मीनामधस्य कटपवतस्य नवादेवनामधस्य भास्करनामधस्य प्रसन्नलक्ष्मणामधस्य माशांगरवतस्य गोपालकृष्णनामधस्य नागरनामधस्य पवनवतस्य कृष्णनामधस्य सावित्रीनामधस्य मनोहरवतस्य श्रीनिवासनामधस्य इंदिराज्योतिनामधस्य वेदवारवतस्य वीरहरिनामधस्य धर्मनामधस्य वेदवतस्य वेंकटसुब्बारावतस्य लक्ष्मीनामधस्य श्रीजटवतस्य मनोहरनामधस्य लीलावतनामधस्य वेदवतस्य विनयनामधस्य प्रियांकनामधस्य विदर्शवतस्य सतीनामधस्य जयदेवीनामधस्य वेदवतस्य जयकुमारनामधस्य सौजन्यनामधस्य गोविन्दवतस्य ऋतुमरावनामधस्य लावण्यनामधस्य भोगण्डवतस्य जगन्नाथनामधस्य श्रीकान्तनामधस्य प्रधाननामधस्य प्रधानवतस्य नारायणनामधस्य पुट्टवतस्य जन्मनामधस्य लक्ष्मीकृष्णनामधस्य हेमन्द्रवतस्य नागरिकनामधस्य सुमेधनामधस्य मधुरैवतस्य अनन्तमस्तानामधस्य वेलक्ष्मीनामधस्य वेंकटदेवनामधस्य अच्युतवतस्य राजजगन्नामधस्य स्वाधीनामधस्य जावनमस्य कमलवतस्य रामकृष्णनामधस्य नागमनामधस्य जावनमस्य गंगाधरवतस्य वेंकटनामधस्य कमलामधस्य जावनमस्य भगवानवतस्य रत्नामधस्य पद्मावतीनामधस्य जावनमस्य कलिंगवतस्य बालनामधस्य लक्ष्मीनारायणनामधस्य लक्ष्मीनामधस्य वशिष्ठवतस्य वेंकटस्य कुमारनामधस्य वाणीनामधस्य नगरेवतस्य कृष्णानामधस्य धर्मनामधस्य मदनवतस्य वलारनामधस्य पद्मानामधस्य जावनमस्य नकुलवतस्य नागरनामधस्य कृष्णनामधस्य जावनमस्य मुचलवतस्य माधवनामधस्य चन्द्रनामधस्य जावनमस्य मदनवतस्य नागरनामधस्य वेंकटरामनामधस्य जावनमस्य मधुरैवतस्य सामन्तरामनामधस्य रमादेवनामधस्य सेतनामधस्य पुट्टवतस्य कृष्णारनामधस्य इंदिरानामधस्य जावनमस्य मदनवतस्य कोण्डारनामधस्य वेंकटरामनामधस्य जावनमस्य व्यापारवतस्य कृष्णारनामधस्य कमलनामधस्य जावनमस्य कमलवाजवतस्य वेंकटेश्वरनामधस्य कृष्णकुमारनामधस्य राधाकृष्णनामधस्य कमलवाजवतस्य प्रभारामनामधस्य नागार्जुननामधस्य सिद्धेश्वरनामधस्य तरुणनामधस्य मदनवतस्य रामकृष्णनामधस्य वैरवनामधस्य पुट्टवतस्य रामकृष्णारनामधस्य विजयरत्नामधस्य जावनमस्य उदवरवतस्य रामकृष्णारनामधस्य सुकलक्ष्मीनामधस्य जावनमस्य शिववतस्य मोहनरामनामधस्य वालदेवनामधस्य शेषाद्रिवतस्य राजेन्द्रनामधस्य स्वाधीनामधस्य जावनमस्य नरेन्द्रवतस्य प्रतापनामधस्य लक्ष्मीकान्तनामधस्य जावनमस्य अपनवतस्य रामबाबुनामधस्य कल्याणीनामधस्य जावनमस्य त्रिजटवतस्य धनवादनामधस्य नागरत्नामधस्य जावनमस्य देवदत्तवतस्य रामवरप्रदानामधस्य उषानामधस्य जावनमस्य भोगण्डवतस्य वास्तवनामधस्य रोजनामधस्य जावनमस्य खिड्डरवतस्य वेंकटेश्वरनामधस्य उज्जवरवतस्य इंद्रजगन्नामधस्य वेलक्ष्मीनामधस्य उत्तरवतस्य सत्यनारायणनामधस्य सरस्वतीनामधस्य उत्तरवतस्य रामबाबुनामधस्य निदानामधस्य राज्यलक्ष्मीनामधस्य गौरवनगरस्य
मार्कण्डेयनामधेयस्य कृष्णकुमारनामधेयस्य क्षेमस्य ये देवजयावहायो गिरियावनामञ्जाष्टकम्याद्धवलसिद्ध्यर्थम् श्री प्रदाम्बिकावेदरावलिङ्गे देवस्वामी देवते एकमारामजयकाञ्जकरिष्ये ओं ध्यानो आपादा भगवस्तरान्दमन ब्रह्माण्डमाविस्मरद ज्योतिष्णान्तकलिङ्गमौलिकपूर्णेन्द्रवादामृते अष्टागात्मकवेगवेगमृदं वज्राणवासन्त्यमन् ध्यायेत्यहृदये ध्रुवं विप्रोवं केष्टव ब्रह्माण्डाव्याप्तले हरितहरितमागमानां भुजङ्गे कण्ठेकाक्तमद्धस्तनिगडास्तन्नमोदन्दहस्ते यक्षारुद्राक्षभोजा प्रणदवयः राजां भवामुक्तवेद श्रीप्राप्तिकामेदामङ्गेश्वादेवाभ्यो नमो नमः ध्यायामि ध्यानं दर्पयामि आवाहयामि आवाहं दर्पयामि आदं दर्पयामि पादिगोः पाद्यं दर्पयामि स्वयोः अर्घ्यं दर्पयामि कैर्धारणीयं दर्पयामि श्रीहस्तमयामि स्नानं ओं विहनावदस्सहनावहत्तस्सहदेयं दर्पावहे तेजस्विनावधेतमस्वमावत्तुजावहे ओं शान्तिश्शान्तिश्शान्तिः